दोषिन बार संतरी बार मुक्ति मरते आज जेना सांगो पांगे ना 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 सांगो दोष निवारणं नमः ಆತ್ಮೀಯರೇ ನಮಸ್ಕಾರ ಜ್ಯೋತಿಷ್ಯ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನೆಲ್ಗೆ ಸ್ವಾಗತ ಈ ಕೂಡಲೇ ನಮ್ಮ ಜ್ಯೋತಿಷ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡ್ರಿ ಹಂಗ ಶೇರ್ ಮಾಡ್ರಿ ಲೈಕ್ ಮಾಡ್ರಿ ಅಭಿಪ್ರಾಯಗಳನ್ನು ಕಮೆಂಟ್ ನಲ್ಲಿ ತಿಳಿಸ್ರಿ ಮುಂದಿನ ಗಾಗಿ ಬೆಲ್ ಬಟನನ್ನು ತಪ್ಪಿದ ಕ್ಲಿಕ್ ಮಾಡ್ರಿ नान्त्वगणपतिगृह्वामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीतसादनम् आसत्ये रजस वर्तमानो निवेशयन्नमृतम् मर्त्यम् च नसवितारथेदा स याति भुवना विपश्यन् अग्निम् दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाञ्चतुष्पदमुत चद्विपदा निष्क्रियतोयञ्ज्यज्ञियम् भागमेतुरायस्पोषायजमानस्य सन्तु ओ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः ओ आप्यायस्व समेतु ते विश्वतः सोम वृष्णियम् भव वाजस्य सङ्गते अप्सु मे सोमो अब्रवेदन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः गौरे मीमायसलीला एकपदी द्विपदि स चतुष्पदी अष्टापदी नवपदि बभूवुषी सहस्राक्षरपरमे व्योमन् ओ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः ओ अग्निर्मूर्ध् दिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुम्सि जिन्वती स्यो ना पृथिविभवा निवेशनी यच्छ नः शर्म क्षेत्रस्य पतिना वयगुम् हिते जयामसि मश्वम् पोषयित्मास नो मृडातीदृशे ओ सहिताय अङ्गारकाय नमः ओ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते स गुंसु च पुनः कृण्वग्रस्त्वापितरम् युवानमन्वा तागुंस्येत्वयितम् मेतम् इदम् विष्णुर्विचक्रमेऽत्रेधानिदधे पदम् समूढमस्य पागुम् सुरे विष्णो रराटमसि विष्णो ओः पृष्ठमसि विष्णोऽस्न्यत्रे स्थो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओ प्रत्यधिदेवता सहिताय बुधाय नमः ओ बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चपसर्त प्रजात तदस्मासुद्रविनन्दे हि चित्रम् इन्द्रमरुत्व इह पाहि सो अपि बस्तु तस्य तव प्रणीति तव शूरशर्मन्नावि विवासन्ति कवयः सु यज्ञाः प्रथमम् पुरस्ताद्विश्रीमतः सुरुचो वेन आवहा स बुध्निया उपमा अस्य विष्ठा सतश्च योनिमसतश्च निमसतश्च अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ओ प्रवः शुक्राय भरद्वं भरद्वम् अव्यम् मतिम् चाग्नये सुपूतम् यो मानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति इंद्राणी मासुनारिषु सुपत्नीमहमश्रवम् न ह्यस्य अपरम् च न जरसामरते पतिः इन्द्रम्बो विश्वतस्परिहवामहे जने एभ्यः अस्माकमस्तु केवलः ओम् प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयग्रिस्यमपतयोरयीणा यमयमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः आत्त्वा मन्त्रा कविशस्ता वहं न राजन् हविषमादयस्व ओ प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूती सदा वृधः सखा कया, कया सचिष्ठया वृता आयङ्गौः पुनः पितरम् च प्रयान्सुवः यत्ते देवे निरृतिरबबन्धदामग्रीवास्वविचक्यम् इदम् ते तद्विश्याम्यायुषोणमध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ अधिदेवताप्रत्यधिदेवतासहिताय नाहवे नमः केतुम् के पेशो मर्या अपेषसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीना महिषो मृगाणा श्वे नो गृध्या नागस्वधितिर्वनागुम् सोमः पवित्रमत्येति रेभङ्गे स चित्रचित्रञ्चितयन्तमस्मे चित्रक्षत्रचित्रतमम् मयोधा चन्द्रम् व्रयिम् पूर्वीरम् बृहन्तम् चन्द्र चन्द्राभिर्गृणते युवस्व ओ प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः